ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं सप्तमस्कंध सप्तमो अध्याय। मातृगर्भरे थिलाबेले प्रह्लाद नारदंकु ठारू पाइथिबा उपदेशर वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरुर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। नारद उवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच स्मयमानस्तान् स्मरन् मदनुभासितं। प्रह्लाद उवाच पितरी प्रस्थिते स्माकं तपसे मन्दराचलं युद्धोद्यमं परं चक्रुर्विबुधा दानवान् प्रति। पिपीलिकैरहिरिव दृष्ट्या लोकप्रतापनः पापेन पापभक्तीति वादिनो वासवादयः। तेषामतिबलज्योगं निशम्य सुरजुतपः बध्यमाना सुरैर्भीता दुद्रुवु सर्पतोषितं। कलत्रपुत्रमित्राः तान् गृहान् पशुपरिच्छदान् नावेक्ष्यमाणास्त्वरिता सर्वे प्राणपरीप्सवः। व्यलुम्पन् राजशिबिरं मम राजकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत्। नियमानां भयोद्विग्नां रुदती कुररीमिव यदृच्छया गतः तत्र देवर्षिः ददृशे पथि। प्राह मैनां सुरपते नेतुमर्हस्य नागसं मुञ्च मुञ्च महाभाग सतीं परपरिग्रहम्। इन्द्र उवाच आस्ते स्या जठरे वीर्यं
अहो अभिस्वयं सुरद्विषः आश्यतां यावत्प्रसवं मुख्यर्थपदवीं गतः। नारदोवाच अयं निष्क्रियविषः साक्षात् महाभागवतो महान् त्वया नो प्राप्स्यते संस्थाम् अनन्तानुचरो बली। इत्युक्तास्तां विहायेन्द्रो देवर्षेर्मानयन् वचः अनन्तप्रियभक्तानां परिक्रम्य दिवं जजौ। ततो न मातरं ऋषिः समानीय निजाश्रमम् आश्वास्येहो शतां वत्से यावत्ते भर्तृरागमः। तथेत्यवात्सिद्देवर्षेरन्ती साप्य कुतो भया यावद्दैत्यपतिर्घोरात् तपसो न निवर्तत। ऋषिं पर्यचरत्तत्र भक्त्या परमया सति अन्तर्पत्नी स्वगर्भस्य क्षेमावेच्छा प्रसूतये। ऋषिः कारुणिकस्तस्या प्रादादुद्भयमीश्वरः धर्मस्य तत्त्वं ज्ञानं च मामुपदिश्य निर्मलम्। तत्तु कालस्य दीर्घत्वात् स्त्रीतान् मातु स्थिरोदधे ऋषिणानुगृहीतं मा नाधुनाप्यजहत्कृतिः। भवतामपि भूयान्मे यदि श्रद्धते वच वैशारदीधि श्रद्धातः स्त्रीबालानां च मे दता। जन्माद्याः षडिमे भावा दृष्ट्वा देहस्य नात्मनः फलानामिव वृक्षस्य कालयनेश्वरमूर्तिनाम्। आत्मा नित्यव्यशुद्ध एकः क्षेत्रज्ञाश्रयः अविक्रियः शत्रुहेतुर्व्यापको संज्ञामुक्तः। एतैर्द्वादशभैर्विद्वान् आत्मनो लक्षणैः पुरैः अहं ममत्यसद्भावं देहादौ मोहजं त्यजेत्। स्वर्णं यथा ग्रावसुहेमकारः क्षेत्रेषु योगैः तदभिज्ञमाप्नुयात्। क्षेत्रेषु देहेषु तथात्मयोगैः अध्यात्मविद्या ब्रह्मगतिं लभेत। अष्टौ प्रकृतयः प्रोक्ता त्रय एव हि तद्गुणाः विकारा षोडशाचार्यैः पुमानेकसमन्वयात्। देहस्तु सर्वसङ्घातो जगत्तस्तु रीतिर्द्विधा अत्रैव मृग्यः पुरुषो पुरुषो नेति नेति त्यजन् अन्वयव्यतिरेकेण विवेकेन सतात्मना सर्गस्थान समाम्नारि विमृशद्भिरसत्वरे बुद्धेर्जागरणं स्वप्न सुषुप्तिरिति वृत्तयः ताजेनैवानुभूयन्ते सोऽध्यक्ष पुरुषः परः। एभिस्त्रिवर्णैः परजुस्तैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपामात्मनो बुद्धेत् गन्धर्वैः युमिवान्वयात्। एतद्वारो हि संसारो गुणकर्म निबन्धन अज्ञानः मूलपार्थोऽपि पुंसः स्वप्न इवेश्यते। तस्मात् भवद्भिकर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहो परमो धियः। तत्रोपायसहस्राणाम् अयं भगवतोदितः जतीश्वरे भगवति यथा जैरग्रसारथिः। गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च सङ्गेन साधुभक्तानाम् ईश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बोरुहध्यानात् तल्लिङ्गेख्यार्पणादभिः। हरिः सर्वेषु भूतेषु भगवानस्त ईश्वरः इति भूतानि मनसा कामैस्तैः साधुमानयेत्। एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवती जया संलभते रतिम्। निशम्य कर्माणि गुणानतुल्यान् वीर्याणि लीलातनुभिः कृतानि ददाति हर्षोत्फुलकाश्रुगद्गदं
त्वत्कण्ठ उद्गायति रौति नृत्यति जदाग्रहग्रस्त इव क्वचिद्धसः त्याक्रन्दते ध्यायति बन्धते जनम् मुहुः भक्तिहरे जगत्पते नारायणेत्यात्ममतिर्गतत्रपः तदा पुमान्मुक्तसमस्तबन्धन सद्भाव भावानुकृतया स्वया कृतिः निर्दग्धबीजानुशयो महीयसा भक्तिप्रयोगेण समेत्योक्षजम् अध्यक्षजालम्भं यः शुभात्मनः शरीरेण संस्कृतिचक्रसातनं तद्ब्रह्मनिर्वाणसुखं विदुर्बुधा ततो भजस्त्वं हृदये हृदीश्वरम् कोटिप्रयासो सुरबालका हरे रूपासने स्वे हृदि छिद्रवत्सतः स्वस्यात्मनः संख्यौरशेषदेहिनां सामान्यतः किं विषयोपपादने रायः फलत्रम्पशवसुतादयो गृहामही कुञ्जरकोशभूतयो सर्वार्थकामः क्षणभङ्गुरायसः कुर्वन्ति मर्तस्य प्रियं चलाः एवं हि लोकाः क्रतुभिः कृतामि क्षयिष्णव सातस्या न निर्मलाः तस्मात् अदृष्टश्रुतदूषणं परं भक्तैकयेशं भजताम् अलब्धये जदध्येऽर्थेह कर्माणि विद्युन्मान्यः सकृत्नरः करोत्यतो विपर्यासम् अमोघं विन्दते फलम् सुखाय दुःखमोक्षाय मोक्षाय संकल्प यः करेण सदाप्नोति हया दुःखम् अनिहाय सुखावृतः कामान् कामयते कार्यैर्जदर्थं यः पुरुषः स वै देहस्तु पारक्यो भङ्गुरो जातिपैतिव किमो व्यवहितापत्य दारागारधनादयः राज्यं कोशगजामात्य भृत्याप्ता ममतास्पदः किमैति आत्मनस्तुष्टैः सह देहेन नश्वरैः अनर्थैरर्थसङ्काशैर्नित्यानन्दमहोदधेः निरुप्यतामिह स्वार्थ कियान् देहभृतोऽसुरा निषेकादिष्वस्थासु पृश्यमानस्य कर्मभिः कर्माण्यारभते देही देहानामात्मनुवर्तिना कर्मभिस्तनुते देहम् उभयं तु विवेकतः तस्मात् अर्थाश्च कामाश्च धर्माश्च जदपाश्रयाः भजता अनिहाय आत्मनं मनिभं हरिमीश्वरम् सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिः सुकृतैः कृतानां जीवसंगितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन् मुकुन्दचरणं स्वस्तिमान् स्यात् यथा वयम् नालं त्रिजत्वं देवत्वं ऋषित्यं वासुरात्मजा प्रीणनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न तपो निज्या न शौचं न व्रतानि च क्रियते अमलया भक्त्या हरिरन्यद्विडम्बनम् ततो हरौ भगवती भक्तिं कुरुत दानवः आत्मैपम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया जक्षरक्षांसि स्त्रियः शूद्रा व्रजौकसः खगा मृगाः पापजीवा सन्ति ह्यच्युतां गताः एतावानेव लोकेऽस्मिन् पुंसः स्वार्थपरः एकान्त भक्तिर्गोविन्दे जत्सर्वत्र तदीक्षणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।